रामकृष्ण हरी. ओम श्री परमात्मने नमः. अथ पंचदशोऽध्यायः. श्री भगवान् उवाच. ऊर्ध्वं मूलमधः शाखम् अश्वस्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्. अधश्चोर्ध्वं प्रसृता तस्य शाखा गुणतः प्रबुद्धा विषयप्रवालाः. अधश्च मूला ज्ञानसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्य आततो परव्यते नन्तो न चातिर्मसङ्गतिष्ठ. अश्वस्थमेलं सुविरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा तत्पदं तत्परिमाहितव्यं यस्मिन् गतानं निवर्तन्ते भूय तमेव चान्त्यं पुरुषं प्रपद्ये. यतः प्रवृत्ति प्रसुता पुराणी निर्माणमोहाजितसङ्गदोषा आध्यात्मनिध्यात्मनिवृत्तकामः द्वन्द्वैर्मुक्ता सुखदुःखसौने गच्छन्तः मूढा पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः. यद्गत्वा न विवर्तन्ते तद्धम्मं परमं भव.